ो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भव स्म माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमधनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरे एभ्यो रघोरे एभ्यो घोरघोरधरेभ्यः सर्वे एभ्यः सर्वे एभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः हरि ओं हर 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 नमस् चरुद्राय च नमस्ताम्रा चारुणा च नम शृंगा चशुपत च नमो उद्रा चीमाय च नमो अग्रे वधा दूरे वधा च नमो हंत्रे जनीयजे च नमो वृक्षेभ्यो हरिजेभ्यो नमस्ताराया नम शंभव च मो भवे च नम शराय च मयस्कराय च नम शिवाय शिवतराय चम मानोऽवधीपितरम् मोदमातरम् प्रियामानस्तनवोर्द्ररीरिषः मानस्तुकेतनये मान आयुषि मानो गोषु मानो, मानो अश्वेषु रीरिषः ओम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मुच्चोर्मुक्षीयमामृता आतो यो रुद्रो अग्नो योऽप्स्यो यो रुद्रो विश्व तस्मै रुद्राय नमो अस्तो अपमृत्युमपक्षतमपेदश्रपथञ्जहे धानो अग्न आवह प्रास्पोषक सहस्रण ये सहस्रम विदाशा मृतो मर्चा हंत वे तन्य मयया सर्वा नजा मृत्यवे स्वाहा मृत्यवे स्वाहा प्राण नमो रुद्रा विष्ण मृत्युर्मे पा मम यजमा सर्वाप मृत्युर्नश्य तो आयुर्वर्धता ओं श्याम ष्याम सहना भवतो सहनाभुवतो सहनोऽभुनक्तो सह वीर्यम् करवामहे तेजस्विनावधेतमस्तुमाविद्विषामहे ओम् तेषाम् तेषाम् तेः ओम् श्रीचक्रनवार्णवयन्त्रस्वरूपिणि राजराजेश्वरी बाला त्रिपुरसुन्दरी वशिन्यादि सर्वदेवतामूर्तये नमो नमः ॐ ऐं ह्रीं श्रीं ललिता देव्ये नमः ध्यानम् ॐ बिन्दुत्रिकोणवसुकोणदशारयुग्मन्वस्रणागतलषोडशपद्मयुक्तम् वृत्तत्रयम् च धरणीसदनत्रयम् च श्रीचक्रमेतद्गुतम् परदेवताय श्रीचक्रणवार्णवयन्त्रस्वरूपिणी देव्ये नमो नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः या देवी सर्वूतेषु बुद्धि संस्थिता नमस्तस्ते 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 नमो नमः या देवी लक्ष्मी रूपेण संस्थिता नमस्तस्ते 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 नमो नमः सर्वंगलमांगल्ये शिवे सर्वार्धसाधिके शरण्ये गौरी नारायणी नमोस्तुते श्रीमाता देव्ये नमः ललिता देव्ये नमो नमः सर्वे जनानां रक्ष रक्षमाम् रक्षमाम।